नमो नमः। संस्कृतवार्ता इत्यस्मिन् कार्यक्रमे अहम् अद्य चर्चां कुर्मः। मम नाम प्रोफेसर रामराज उपाध्यायः, वेदपौरोहित्यविभागे श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय आचार्यः अस्मि। वेदपरिचयः इति विषयम् अधिकृत्य अत्र भवतां समक्षे प्रस्तुतिं करोमि। वेदः किम्? यतोहि भवन्तः सर्वे जानन्ति सर्वं वेदात् प्रसिध्यते। अतः वेदः किम् इति अस्ति प्रश्नः। इत्यस्य समाधाने सिद्धान्तकौमुद्यां प्राप्यते। विद धातुद्वारा घञ् प्रत्यये कृते वेदशब्दः निष्पन्नो भवति। तत्र प्राप्यते सत्तायां विद्यते ज्ञाने वेत्ति विन्ते विचारणे विन्द्यते विद्यति प्राप्तौ संलुक्षणं से स्विदं क्रमात्। तत्र सत्तार्थक वेद शब्दः, ज्ञानार्थक वेद शब्दः, विचारार्थक वेद शब्दः, लाभार्थक वेद शब्दश्च किमस्ति इत्यस्मिन् विषये विद्यते सत्तां गृह्णाति वस्तु अनेन इति वेदः इति प्राप्यते। अर्थात् कस्यापि वस्तोः वास्तविकी सत्ता का अस्ति, मूल स्वरूपः किमस्ति, तर्हि मूल स्वरूपस्यावबोधनाय यत्र कुत्रापि ज्ञानं विद्यते तद्ज्ञानं वेदे एव अस्ति। अतः सत्तार्थकः विचारः अनेन प्रकारेण वेदस्य परिभाषा करोति। ज्ञानार्थकः किं करोति? विद धातुद्वारा घञ् प्रत्ययेन विदन्त्येभिः धर्म ब्रह्मणि क्रिया ज्ञानमयं ब्रह्म वा इति वेदः। यत्र धर्मस्य ज्ञानस्य उभयोः ज्ञानं भवति। वस्तुतः धर्मः किमस्ति, ज्ञानं किमस्ति, उभयोः विचारः मूलरूपेण कुत्रापि प्राप्यते, तत्र स्थलस्य नाम अस्ति वेदः। अतः विचारे सति विदन्त्येभिः धर्म ब्रह्मणि क्रिया ज्ञानात्मकम् इति वेदः इत्यत्र यत्र कुत्रापि धर्मस्य क्रियायाः विचारः क्रियते तस्य नाम अपि वेदः अस्ति। तथा च विद्यन्ते स्वरूपं लभन्ते वस्तु अनेन इति वेदाः इत्यनेन प्रकारेण वेदस्य चत्वारः अर्थाः प्राप्यन्ते। एषां चतुर्णाम् अर्थानाम् एकत्रीकृत्य विन्ते विचार्यते विद्यन्ते लभन्ते सर्वे वेदाः सत्विद्याम् ऐर्येषु वा तथा विद्वांसश्च भवन्ति ते वेदाः इति परिभाषा करोति स्वामी दयानन्द महोदयः। तथा च ऋग्वेदभाष्यभूमिकायाम् अपि अनेन प्रकारेण परिभाषा प्राप्यते। वस्तुतः विश्वसाहित्ये प्रथमः साहित्यः वेद एव अस्ति। अस्मिन् विषये ये पाश्चात्यविद्वांसः सन्ति तेऽपि निर्विघ्नतया स्वीकुर्वन्ति अस्माकं प्रथमः साहित्यः वेद एव। यतोहि महीधरद्वारा लिखितमस्ति, महीधरेण लिखितं। तत्रादौ ब्रह्मपरम्परया प्राप्तं वेदं वेदव्यासो मन्दमतीन् मनुष्यान् विचिन्त्य तत्कृपया चतुर्धा व्यस्य ऋग्यजुःसामथर्वाख्यान् चतुरो वेदान् फैलवैशम्पायन जैमिनी सुमन्तुभ्यः क्रमात् उपदिदेश। अर्थात् वेदस्य आविर्भावः कथम् अभवत् इत्यस्मिन् विषये प्राप्यते। ब्रह्मपरम्परा द्वारा वेदः वसिष्ठं प्रति आगच्छत्, ततः शक्तिं प्रति आगच्छत्, ततः
पराशरं प्रति आगच्छत्, ततः व्यासं प्रति आगच्छत्। परञ्च व्यासेन चिन्तितम्, अग्रे ये मनुष्याः भविष्यन्ति ते मनुष्याः मन्दमतिस्काः भविष्यन्ति, अतः एतेषां सर्वेषां कृते वेदः सुलभः भवेत् इत्यनेन व्यासेन वेदस्य विभाजनं कृतम्। महाभारते प्राप्यते विव्यास वेदान् यस्मात् स वेदव्यासः। वेदव्यासः कः? जः वेदानां विभाजनं करोति। अनेन प्रकारेण महर्षि व्यासेन वेदाः चतुर्धा विभक्तम्। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्च। तर्हि ऋग्वेदस्य शिष्यः पैलः, यजुर्वेदस्य वैशम्पायनः, सामवेदस्य जैमिनी तथा च अथर्ववेदस्य सुमन्तु अभवन्। एते सर्वे वेदानाम् अग्रे अग्रे शाखा प्रशाखायाः विस्तारः अकुर्वन्। वस्तुतः वेदे मंत्रसंहिता तु प्राप्यते, परञ्च आपस्तम्भेन उक्तं मंत्रब्राह्मणयोर्वेद नामधेयम्। यत्र मंत्राणां समूहः अस्ति तत्र मंत्रसंहिता विद्यते, परञ्च तेषां मंत्राणां प्रयोगः कथं कुत्र भविष्यति इत्यस्मिन् विषये ज्ञानं ब्राह्मणग्रन्थेषु विद्यते। अतः वेद मंत्राणां ज्ञानं तथा च तेषां मंत्राणां प्रयोगस्य ज्ञानं यदि भविष्यति चेत् सम्यक् प्रकारेण ज्ञानं भविष्यति इति धिया आपस्तम्भेन मंत्रब्राह्मणयोर्वेद नामधेयम् इति सिद्धान्तं विरचितम्। अतः वेदानां विषये अलौकिकम् उपायं यो वेदयति स वेदः। वेदः कः? जः अलौकिकम् उपायं वेदयति, अलौकिकस्य उपायस्य ज्ञानं कारयति। वस्तुतः लौकिके जीवने वयं लौकिक ये उपायाः सन्ति तेषां समेषाम् आचरणं तु कुर्मः, परञ्च अलौकिकस्यापि आचरणम् अस्माकं प्रति कथम् आगच्छेत् एतत् सर्वम् अनेन प्रकारेण भवति। अतः वेदानां मध्ये विविधाः विषयाः निगदिताः सन्ति। मानव जीवने ये विषयाः आवश्यकाः सन्ति तेषां समेषां विषयाणां यथा आचारस्य, जीवनदर्शनस्य, विज्ञानस्य, ज्ञानस्य एतत् सर्वं तत्र प्रभूतरूपेण प्रतिपादितम् अस्ति। वेदानां ज्ञानं न केवलम् एकस्य कृते अपितु सर्वेषां जनानां कृते अत्यावश्यकम् अस्ति। वैदिकं ज्ञानं विना सर्वं ज्ञानं न प्राप्यते। ऋते ज्ञानान्न मुक्तिः इत्यस्मिन् विषये अपि प्राप्यते यत् ज्ञानस्य अति आवश्यकता अस्ति। अतः आदौ ज्ञानस्य स्रोतः वेदे प्राप्यते। वेदे ज्ञानं प्राप्य तदनन्तरं वेदाङ्गानि अधीयन्ते, अध्ययनं क्रियते। तथा च यदि सम्पूर्णं ज्ञानं यदा भवति तदा सः जातकः, सः बालकः, सः ब्रह्मचारी अग्रे गृहस्थाश्रमे प्रविष्टं भवति अथवा प्रवेशं करोति। अनेन प्रकारेण वेदानां ज्ञानं समेषां कृते अति आवश्यकम् अस्ति, अति रहस्यात्मकम् अस्ति। परञ्च वेदे ये विषयाः निर्धारिताः सन्ति तेषां समेषां विषयाणां विषये कथं शोधः क्रियते तथा च तेषां कथं विवर्धनं क्रियते एतत् सर्वं प्रभूतरूपेण भविष्यति तदा यदा तस्य ज्ञानं भविष्यति। सम्पूर्ण सृष्टि त्रिरूपात्मिका अस्ति, पद्यात्मिका, गद्यात्मिका, गीतात्मिका च। अनेनैव प्रकारेण
तत्र ऋग्वेदः पद्यात्मकः, यजुर्वेदः गद्यात्मकः, सामवेदः गीत्यात्मकः इत्यनेन अत्र लिखितं कि त्रयो वेदा अजायन्त तस्मात् यज्ञात् सर्वभूतः ऋचः सामानि जन्निरे छन्दागुंसि यज्ञे तस्मात् यजुः तस्मात् अजायत। विषयेऽस्मिन् इयं वार्ता अत्रैव समाप्यते। अहमस्मि रामराज उपाध्यायः। भवतां सर्वेषां पुरतः अहम् अनुमतिं याचे। नमो नमः।